देवताभ्यो नमः। गन्धोदकस्नानं समर्पयामि, गन्धोदकस्नानान्ते शुद्धोदकस्नानं भवानी शङ्कराभ्यां नमः। महामृत्युञ्जयदेवताभ्यो नमः, शुद्धोदकस्नानं समर्पयामि। महामृत्युञ्जयदेवताः प्रसन्नार्थ अथ श्री उमामहेश्वरस्तुतिः। नवयौवनाभ्यां परस्पराश्रेष्टवपुर्भराभ्यां नगेन्द्रकन्या रसकेतनाभ्यां नमो नमः गणपतिभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमः श्रुताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रसवामनाभ्यां विराजन्ते विश्वान् नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां मतिसुन्दराभ्यां अत्यन्तमासक्तभुजाभ्यां करिनाशनाभ्यां कङ्कारकल्याणवपुर्धराभ्यां कैलासशय्यास्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां शिवाभ्यां वसुभाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्यां राकाशकान्तासमुखाम्बुजाभ्यां नमो नमः शङ्कर जटिलन्धराभ्यां जरामृतिव्यां सविवर्जिताभ्यां शरार्दनाभ्योद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेच्छदाभ्यां मृतव्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां
पशुपालकाभ्यां त्रयीराश्रणवाजराभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां शोकं त्रिसंध्यं शिव पार्वतीयं Yeah.